ఉన్న బంగారాన్ని విడిపించి ఆ రోజు ఆన్లైన్ రేటుకే మేము కొంటాం. శర్మ గోల్డ్ కంపెనీ. చంద్రశేఖర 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 పాహి మా, చంద్రశేఖర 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 రక్ష మా. రత్నస్థాణు శరాసనం రజతాద్రి శృంగనికేతనం, సింజినీకృత పన్నగేశ్వరమచ్యుతానల సాయకం, క్షిప్రదత్తపురత్రయం త్రిదశైలయైరభివందితం. చంద్రశేఖరమాశ్రయే మమ కిం కరిష్యతి వయ్యమః. పంచపాదప పుష్పగంధ పదాంబుజద్వయ శోభితం, పాలలోచన జాత పావక దగ్ధ మన్మద విగ్రహం, భస్మదిగ్ధ కళేభరం భవనాశనం భవమవ్యయం. చంద్రశేఖరమాశ్రయే మమ కిం కరిష్యతి వయ్యమః. మనోహరం పంకజాసన పద్మలోచన పూజితాంగ్రి సరోరుహం, దేవ సింధు తరంగ శ్రీకర స్నిగ్ధ శుభ్రజటాధరం. చంద్రశేఖరమాశ్రయే మమ కిం కరిష్యతి వయ్యమః. సుఖం సుభగాక్షహరం భుజంగభూషణ, శైలరాజసుతాపరిష్కృత చారువామకళేవరం, శ్వేళనీలగణం పరస్వదధారిణం మృగధారిణం. చంద్రశేఖరమాశ్రయే మమ కిం కరిష్యతి వయ్యమః. వృషవాహనం నారదాదిమునీశ్వరస్తుత వైభవం భువనేశ్వరం, అంధకాంతకమాశ్రితామరపాదపం శమనాంతకం. చంద్రశేఖరమాశ్రయే మమ కిం కరిష్యతి వయ్యమః. పదామపహారిణం దక్షయజ్ఞ వినాశనం త్రిగుణాత్మకం త్రివిలోచనం, ముక్తి ముక్తి ఫలప్రదం సకలాఘ సంగ నివర్హణం. చంద్రశేఖరమాశ్రయే మమ కిం కరిష్యతి వయ్యమః. భక్తవత్సలమర్చితం నిధిమక్షయం హరిదంబరం, సర్వభూతపతిం పరాత్పరమప్రమేయమనుత్తమం. సోమవారిన భూహుతాసన సోమపానిఖిలాకృతిం. చంద్రశేఖరమాశ్రయే మమ కిం కరిష్యతి వయ్యమః. పాలన తత్పరం, సంహరంతమపి ప్రపంచమశేషలోక నివాసినం, క్రీడయంతమహర్నిశం గణనాదయూత సమన్వితం. చంద్రశేఖరమాశ్రయే మమ కిం కరిష్యతి వయ్యమః. मृत्युभीतमृकण्डुसूनकृतस्तवं शिवसन्निधौ, यत्र कुत्र च यः पठेन्न हि तस्य मृत्युभयं भवेत्. पूर्णमा
चन्द्रशेखर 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 पाहि मां चन्द्रशेखर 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 रक्ष मां चन्द्रशेखर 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 पाहि मां चन्द्रशेखर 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 रक्ष मां चन्द्रशेखर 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 पाहि मां चन्द्रशेखर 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 रक्ष मां रत्नस्थाणुशरासनं रजताद्रिशृङ्गनिकेतनं सिञ्जिनीकृतपन्नगेश्वरमच्युतानलसायकम् क्षिप्रदत्तपुरत्रयं त्रिदशैलयैरभिवन्दितं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः पञ्चपादपपुष्पगन्धपदाम्बुजद्वयशोभितं फाललोचनजातपावकदग्धमन्मदविग्रहं भस्मदिग्धकळेबरं भवनाशनं भवमव्ययं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः मनोहरं पङ्कजासन पद्मलोचन पूजिताङ्घ्रिसरोरुहं देवसिन्धुतरङ्ग श्रीकर स्निग्ध शुभ्रजटाधरं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः सुखं सुभगाक्षहरं भुजङ्गभूषण शैलराजसुतापरिष्कृतचारुवामकळेबरं श्वेलनीलगणं परस्वदधारिणं मृगधारिणं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः वृषवाहनं नारदादिमुनीश्वरस्तुतवैभवं भुवनेश्वरम् अन्धकान्तकमाश्रितामरपादपं शमनान्तकं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः पदामपहारिणं दक्षयज्ञविनाशनं त्रिगुणात्मकं त्रिविलोचनं मुक्तिमुक्तिफलप्रदं सकलाघसङ्गनिबर्हणं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः अर्चितं निधिमक्षयं हरिदम्बरं सर्वभूतपतिं परात्परमप्रमेयमनुत्तमं सोमवारिनभूहुतासन सोमपानिखिलाकृतिं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः पालन तत्परं संहरन्तमपि प्रपञ्चमशेषलोकनिवासिनं क्रीडयन्तमहर्निशं गणनाथयूथसमन्वितं चन्द्रशेखरमाश्रये मम किं करिष्यति
शिवसन्निधौ यत्र कुत्र च यः पठेन्न हि तस्य मृत्युभयं भवेत् पूर्णमायुरारोग्यतामुखिलार्थसम्पदमाधरम् चन्द्रशेखर एव तस्य ददाति मुक्तिमयात्नतः चन्द्रशेखर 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 पाहि मां चन्द्रशेखर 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 रक्ष मां चन्द्रशेखर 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 पाहि मां चन्द्रशेखर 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 रक्ष मां चन्द्रशेखर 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 पाहि मां चन्द्रशेखर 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 रक्ष माम् रत्नस्थाणुशरासनं रजताद्रिशृङ्गनिकेतनं सिञ्चिनीकृतपन्नगेश्वरमच्युतानलसायकम् क्षिप्रदत्तपुरत्रयं त्रिदशैलयैरभिवन्दितं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः पञ्चपादपपुष्पगन्धपदाम्बुजद्वयशोभितं फाललोचनजातपावकदग्धमन्मदविग्रहं भस्मदिग्धकळेबरं भवनाशनं भवमव्ययं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः मनोहरं पङ्कजासन पद्मलोचन पूजिताङ्घ्रिसरोरुहं देवसिन्धुतरङ्ग श्रीकरस्तिक्तशुभ्रजटाधरं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः सुखं सुभगाक्षहरं भुजङ्गभूषण शैलराजसुतापरिष्कृतचारुवामकळेबरं श्वेलनीलगणं परस्वदधारिणं मृगधारिणं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः वृषवाहनं नारदादिमुनीश्वरस्तुतवैभवं भुवनेश्वरम् अन्धकान्तकमाश्रितामरपादपं शमनान्तकं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः पदामपहारिणं दक्षयज्ञविनाशनं त्रिगुणात्मकं त्रिविलोचनं मुक्तिफलप्रदं सकलाघसङ्गनिबर्हणं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः भक्तवत्सलमर्चितं निधिमक्षयं हरिदम्बरं सर्वभूतपतिं परात्परमप्रमेयमनुत्तमं सोमवारिण भूहुतासन सोमपानिखिलाकृतिं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः
परिपालन तत्परं संहरन्तमपि प्रपञ्चमशेषलोकनिवासिनं क्रीडयन्तमहर्निशं गणनादयूतसमन्वितं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। मृत्युभीतमृकण्डुसूनकृतस्तवं शिवसन्निधौ यत्र कुत्र च यः पठेन्न हि तस्य मृत्युभयं भवेत्। पूर्णमायुरारोग्यतामुखिलार्थसम्पदमाधरं चन्द्रशेखर एव तस्य ददाति मुक्तिमयात्नतः। चन्द्रशेखर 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 पाहि मां। चन्द्रशेखर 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 रक्ष मां। चन्द्रशेखर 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 पाहि मां। चन्द्रशेखर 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 रक्ष मां। चन्द्रशेखर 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 पाहि मां। चन्द्रशेखर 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 रक्ष मां। रत्नस्थाणुशरासनं रजताद्रिशृङ्गनिकेतनं सिञ्चिनीकृतपन्नगेश्वरमच्युतानलसायकं क्षिप्रदग्धपुरत्रयं त्रिदशैलयैरभिवन्दितं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। पञ्चपादपपुष्पगन्धपदाम्बुजद्वयशोभितं पाललोचन जातपावकदग्धमन्मदविग्रहं भस्मदिग्धकळेबरं भवनाशनं भवमव्ययं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। मनोहरं पङ्कजासन पद्मलोचन पूजिताङ्घ्रिसरोरुहं देवसिन्धुतरङ्ग श्रीकर स्निग्ध शुभ्रजटाधरं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। सुखं सुभगाक्षहरं भुजङ्गभूषण शैलराजसुतापरिष्कृतचारुवामकळेबरं श्वेलनीलगणं परस्वदधारिणं मृगधारिणं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। वृषवाहनं नारदादिमुनीश्वरस्तुतवैभवं भुवनेश्वरम् अन्धकान्तकमाश्रितामरपादपं शमनान्तकं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। पदामपहारिणं दक्षयज्ञविनाशनं त्रिगुणात्मकं त्रिविलोचनं भुक्तिमुक्तिफलप्रदं सकलाघसङ्गनिबर्हणं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः।
परमप्रमेयमनुत्तमम् सोमवारिन भूहुतासन सोमपानिखिलाकृतिम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः पालन तत्परं संहरन्तमपि प्रपञ्चमशेषलोकनिवासिनं क्रीडयन्तमहर्निशं गणनादयूधसमन्वितं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः कण्डुसूनकृतस्तवं शिवसन्निधौ यत्र कुत्र च यः पठेन्न हि तस्य मृत्युभयं भवेत् पूर्णमायुरारोग्यतामुखिलार्थसम्पदमाधरं चन्द्रशेखर एव तस्य ददाति मुक्तिमयात्नतः चन्द्रशेखर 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 पाहि मां चन्द्रशेखर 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 रक्ष मां चन्द्रशेखर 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 पाहि मां चन्द्रशेखर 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 रक्ष मां चन्द्रशेखर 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 पाहि मां चन्द्रशेखर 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 रक्ष माम् रत्नस्थाणुशरासनं रजताद्रिशृङ्गनिकेतनं सिञ्चिनीकृतपन्नगेश्वरमच्युतानलसायकम् क्षिप्रदत्तपुरत्रयं त्रिदशैलयैरभिवन्दितं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः पञ्चपादपपुष्पगन्धपदाम्बुजद्वयशोभितं फाललोचनजातपावकदग्धमन्मदविग्रहं भस्मदिग्धकणेभरं भवनाशनं भवमव्ययं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः मनोहरं पङ्कजासन पद्मलोचन पूजिताङ्घ्रिसरोरुहं देवसिन्धुतरङ्ग श्रीकर स्निग्ध शुभ्रजटाधरं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः सुखं सुभगाक्षहरं भुजङ्गभूषण शैलराजसुतापरिष्कृतचारुवामकलेवरं श्वेलनीलगणं परस्वदधारिणं मृगधारिणं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः वृषवाहनं नारदादिमुनीश्वरस्तुतवैभवं भुवनेश्वरम् अन्धकान्तकमाश्रितामरपादपं शमनान्तकं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः
सकलापदामपहारिणम् दक्षयज्ञविनाशनं त्रिगुणात्मकं त्रिविलोचनम् मुक्तिफलप्रदं सकलाकसङ्गनिबर्हणम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। भक्तवत्सलमर्चितं निधिमक्षयं हरिदम्बरं सर्वभूतपतिं परात्परमप्रमेयमनुत्तमं सोमवारिण भूहुतासन सोमपानिखिलाकृतिं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। विश्वसृष्टिविदायिनं पुनरेव पालन तत्परं संहरन्तमपि प्रपञ्चमशेषलोकनिवासिनं क्रीडयन्तमहर्निशं गणनाथयूथसमन्वितं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। मृत्युभीतमृकण्डुसूनकृतस्तवं शिवसन्निधौ यत्र कुत्र च यः पटे न हि तस्य मृत्युभयं भवेत् पूर्णमायुरारोग्यतामुखिलार्थसम्पदमाधरं चन्द्रशेखर एव तस्य ददाति मुक्तिमयात्नतः। चन्द्रशेखर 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 पाहि मां चन्द्रशेखर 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 रक्ष मां चन्द्रशेखर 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 पाहि मां चन्द्रशेखर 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 रक्ष मां चन्द्रशेखर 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 पाहि मां चन्द्रशेखर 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 रक्ष मां। रत्नस्थाणुशरासनं रजताद्रिशृङ्गनिकेतनं सिञ्चिनीकृतपन्नगेश्वरमच्युतानलसायकं क्षिप्रदत्तपुरत्रयं त्रिदशैलयैरभिवन्दितं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। पञ्चपादपपुष्पगन्धपदाम्बुजद्वयशोभितं पाललोचनजातपावकदग्धमन्मदविग्रहं भस्मदिग्धकळेबरं भवनाशनं भवमव्ययं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। मनोहरं पङ्कजासन पद्मलोचन पूजिताङ्घ्रिसरोरुहं देवसिन्धुतरङ्ग श्रीकर स्निग्ध शुभ्रजटाधरं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। सुखं सुभगाक्षहरं भुजङ्गभूषण शैलराजसुतापरिष्कृतचारुवामकळेबरं श्वेलनीलगणं परस्वदधारिणं मृगधारिणं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः।
अन्धकान्तकमाश्रितामरपादपं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः भेषजम्बवरोगिणामखिलापदामपहारिणं दक्षयज्ञविनाशनं त्रिगुणात्मकं त्रिविलोचनं मुक्तिफलप्रदं सकलाघसङ्गनिबर्हणं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः भक्तवत्सलमर्चितं निधिमक्षयं हरिदम्बरं सर्वभूतपतिं परात्परमप्रमेयमनुत्तमं सोमवारिनभूहुतासन सोमपानिखिलाकृतिं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः पालन तत्परं संहरन्तमपि प्रपञ्चमशेषलोकनिवासिनं क्रीडयन्तमहर्निशं गणनादयूधसमन्वितं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः मृत्युभीतमृकण्डुसूनकृतस्तवं शिवसन्निधौ यत्र कुत्र च यः पठेन्न हि तस्य मृत्युभयं भवेत् पूर्णमायुरारोग्यतामुखिलार्थसम्पदमाधरं चन्द्रशेखर एव तस्य ददाति मुक्तिमयात्नतः चन्द्रशेखर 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 पाहि मां चन्द्रशेखर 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 रक्ष मां चन्द्रशेखर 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 पाहि मां चन्द्रशेखर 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 रक्ष मां